दुनोतुद्भान्तं नः तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिनां दुनोतु भान्तं नः तुलितदलितेन्दीवरवनं दुनोतुद्भान्तं नः तुलितदलितेन्दीवरवनं दुनोतुद्भान्तं नः तुलितदलितेन्दीवरवनं दुनोतुद्भान्तं नः तुलितदलितेन्दीवरवनं घन स्निग्ध श्लक्ष्णं चिकुर निकुरुम्बं तव शिवे घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमथन वाटी विटपिनां वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिनां वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिनां वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिनां दुनोतुद्भान्तं नः तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिनाम्।